अथ नवतितमः सर्गः। तथोक्तवति रामे तु तस्य जन्म तदद्भुतम्। उवाच लक्ष्मणो भूयो भरतश्च महायशाः। इलासा सोमपुत्रस्य संवत्सरमथोषिता। अकरोत् किं नरश्रेष्ठ तत्त्वं संशितुमर्हसि। तयोस्तद्वाक्यमाधुर्यं निशम्य परिपृच्छतोः। रामः पुनरुवाचे मां प्रजापतिसुते कथाम्। पुरुषत्वगते शूरे बुधा परमबुद्धिमान्। संवर्तं परमोदार माजुहाब महायशाः। च्यवनं भृगुपुत्रं च मुनिं चारिष्टनेमिनं। प्रमोदनं मोदकरं ततो दुर्वाससं मुनिम्। एतान् सर्वान् समानीय वाक्यज्ञस्तत्त्वदर्शनः। उवाच सर्वान् सुहृदो धैर्येण सुसमाहितान्। अयं राजा महाबाहुः कर्दमस्य इलः सुतः। जानीतैनं यथाभूतं श्रेयो ह्यत्र विधीयताम्। तेषां संवदतामेव द्विजैः सह महात्मभिः। कर्दमस्तु महातेजास्तदाश्रममुपागमत्। पुलस्त्यश्च क्रतुश्चैव वषट्कारस्तथैव च। ओङ्कारश्च महातेजास्तमाश्रममुपागमन्। ते सर्वे हृष्टमनसः परस्परसमागमे। हितैषिणो बाल्लिपतेः पृथग्वाक्यान्यथा ब्रुवन्। कर्दमस्त्वब्रवीद्वाक्यं सुतार्थं परमं हितं। द्विजाः शृणुतमद्वाक्यं यच्छ्रेयः पार्थिवस्य हि। नान्यं पश्यामि भैषज्य मन्तरा वृषभध्वजं। नाश्वमेधात्परो यज्ञः प्रियश्चैव महात्मनः। तस्माद्यजामहे सर्वे पार्थिवार्थे दुरासदम्। कर्दमेनैव मुक्तास्तु सर्व एव द्विजर्षभाः। रोचयन्ति स्मतं यज्ञं रुद्रस्याराधनं प्रति। संवर्तस्य तु राजर्षिः शिष्यः परपुरञ्जयः। मरुत्त इति विख्यातस्तं यज्ञं समुपाहरत्। ततो यज्ञो महानासीद् बुधाश्रमसमीपतः। रुद्रश्च परमं तोष मा जगाम महायशाः। अथ यज्ञे समाप्ते तु प्रीतः परमया मुदा। उमापतिर्द्विजान् सर्वा नुवाच इलसन्निधौ। प्रीतोऽस्मि हयमेधेन भक्त्या च द्विजसत्तमाः। अस्य बाल्लिपतेश्चैव किं करोमि प्रियं शुभम्। तथा वदति देवेशे द्विजास्ते सुसमाहिताः। प्रसादयन्ति देवेशं यथा स्यात् पुरुषस्त्विला। ततः प्रीतो महादेवः पुरुषत्वं ददौ पुनः। इलायै सुमहातेजा दत्त्वा चान्तरधीयत। निवृत्ते हयमेधे च गते चादर्शनं हरे। यथा गतं द्विजाः सर्वे ते गच्छन् दीर्घदर्शिनः।
राजा तु बाल्यमुत्सृज्य मध्यदेशैह्यनुत्तमम् निवेशयामास पुरम् प्रतिष्ठानम् यशस्करम् शशबिन्दुश्च राजर्षिर् बाल्यम् परपुरञ्जयः प्रतिष्ठाने इलो राजा प्रजापतिसुतो बली सकाले प्राप्तवान् लोक मिलो ब्राह्ममनुत्तमम् ऐलः पुरूरवा राजा प्रतिष्ठानमवाप्तवान् ईदृशो ह्यश्वमेधस्य प्रभावः पुरुषर्षभौ स्त्रीभूतः पौरुषं लेभे यच्चान्यदपि दुर्लभम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे नवतितमः सर्गः।